स्वधास्तोत्रम्। ब्रह्मोवाच सधुचारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच सधुच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी ऋतुरसि स्वधात्मानं। कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्म ब्रह्मलोके च संसदि तस्थौश्च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी धृतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्म ब्रह्मलोके च संसदि तस्थौश्च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्या नित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थौश्च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्या नित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थौश्च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं। त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिः तवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिः तवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम् तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण। तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी। ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम्। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्रद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भाविस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासि तत्त्वं स्वधा गोपी गोलोकी राधिका सखी। ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा। ब्रह्मलोके च संसदि। तस्थौश्च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम्। तां सम्प्राप्य ययुस्ते च पितरस्य प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेत् श्राद्धशतान्नाञ्च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्विताम्। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्रद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिता चतुर्वेदे षड्प्रस्थाश्च कर्मिणाम्। पुरासीत्त्वं स्वधा गोपी गोलोके राधिका सखी। ऋतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्ता स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौश्च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददतौ तामेव कमलाननाम्। तां सम्प्राप्य ययुस्ते च पितरस्य प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्।